नमस्ते, मेरा नाम दीपाली गांधी है और मैं आज आपको भगवद गीता का 7वां अध्याय ज्ञान विज्ञान योग सुनाने जा रही हूँ। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ सप्तमोऽध्यायः। श्री भगवान उवाच, मैया सप्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यच् ज्ञातव्यमवशिष्यते। मनुष्यानां सहस्रेषु कश्चिद्यतति सिद्धये, यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च, अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितं स्वन्यां प्रकृतिं विद्धि मे परां, जीवभूतं महाबाहो ययेदन्धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय, अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरन्नन्यत् किञ्चिदस्ति धनञ्जय, मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः, प्रणवः सर्ववेदेषु शब्दस्थे पौरुषन्धुषु। पुण्यो गन्धः पृथिवीं च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलवं बलवतैञ्चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतऋषभ। ये चैव सात्विका भावा राजसा तामसाश्च ये। मत्त एवेति तन्विद्धि न त्वहन्तेषु ते मयि। त्रिभिर्गुण्मयैर्भावैर्येभिः सर्वमिदं जगत्। मोहितन्नाभिजानाति माम्येभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः। मायया प्ररुतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरार्थी ज्ञानी च भरतऋषभ। तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदाराः सर्व एवैते ज्ञानीत्वात्मैव मे मतम्। अस्ति तस्स हि युक्तात्मा मामेवानुत्तमाङ्गतिं। बहुनाञ्जन्मनामन्ते ज्ञानवानं प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः।
कामेस्तेस्ते ऋतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्थाय प्रकृत्या नियतः स्वया यो यो यं यं तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलान् श्रद्धान् त्वामेव विदधाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान्हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देव यजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मान्तु वेदन कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप एषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुकृत्स्नम् अध्यात्मं कर्म चाखिलं सादिभूतादिदैवं मां सादियज्ञः च मे विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरये नमः हरये नमः हरये नमः। श्रीमद्भगवद्गीता अध्याय 7 भगवद्ज्ञान। श्री भगवान उवाच मयि आसक्त मनः पार्थ योगं युञ्जन्मत् आश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तत्श्रृणु। ज्ञानं ते अहं सविज्ञानं इदं वक्ष्यामि अशेषतः यत् ज्ञात्वा न इह भूयः अन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यत् ताम् अपि सिद्धानां कश्चित् मां वेत्ति तत्त्वतः। भूमिः आप अनलः वायु खं मनः बुद्धिः एव च अहङ्कारः इति इयं मे भिन्ना प्रकृति अष्टधा। अपराः इयम् इतः तु अन्यां प्रकृतिविद्धिः मे परां जीवभूतां महाबाहो यया इदं धार्यते जगत्। एतत् योनीनि भूतानि सर्वाणि इति उपधारय अहं कृष्णस्य जगतः प्रभुवः प्रलयः तथा मत्तः परतरं न अन्यात् किञ्चित् अस्ति धनञ्जय। मयि सर्वम् इदं प्रोतं सूत्रे मणिगणाः इव रसः अहम् अप्सु कौन्तेय
प्रभा अस्मि शशि सूर्ययो प्राणव सर्ववेदेषु शब्दखे पौरुषमृषु पुण्यः गन्धः पृथ्वीभ्यां च तेजः च अस्मि विभावसौ जीवनं सर्वभूतेषु तपः च अस्मि तपस्विषु बीजं माम सर्वभूतानां विद्धि पार्थ सनातनं बुद्धि बुद्धि मताम अस्मि तेजः तेजस्विनाम अहम् बलम बलवताम च अहम् काम राग विवर्जितम् धर्म अविरुद्ध भूतेषु कामः अस्मि भरतृषभ ये च एव सात्विकाः भावा राजसा तामसा च ये च एव सात्विकाः भावा राजसा तामसा च ये मत्तः एव इति तान विद्धि न तु अहम् तेषु ते मयि त्रिभिः गुणमयै भावये एभिः सर्वम् इदं जगत् मोहितं न अभिजानाति माम एभ्यः परम् अव्ययम् दैवी हि एषा गुणमयी मम माया दुरत्यया माम एव ये प्रपद्यन्ते मायाम एताम तरन्ति ते न माम दुष्कृतिनः मूढा प्रपद्यन्ते नर अधमा मायया अपहृद्ज्ञाना आसुरं भावं आश्रिताः चतुर्विद्या भजन्ते मां जनासु कीर्तिनः अर्जुन आर्तः जिज्ञासु अर्थ अर्थी ज्ञानी च भरतृषभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिः विशिष्यते प्रिय हि ज्ञानिनः अत्यर्थम् अहम् सह च मम प्रियः उदाराः सर्वे एव एते ज्ञानी तु आत्मा एव मे मतम् आस्थितः सह हि युक्तः आत्मा माम् एव अनुत्तमां गतिम् बहूनां जन्मनाम् अन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वम् इति सह महाआत्मा सुदुर्लभः कामैः तैतै हृद्ज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियमम् आस्थाय प्रकृत्या नियताश्वया यो यो यां यां तनुं भक्तः श्रद्धया अर्चितुम् इच्छति तस्य तस्य अचलां श्रद्धां ताम एव विदधामि अहम् सह तया श्रद्धया युक्तः तस्य आराधनम् इहते लभते च ततः कामान् मया एव विहितान् हितान् अन्तवन्त तु फलं तेषां तत् भवति अल्पमेधसां देवान् देव यजः यान्ति मद्भक्ताः यान्ति माम् अपि अव्यक्तं व्यक्तिम् आपन्नं मन्यते माम् अबुद्धयः परं भावम् अजान्तः मम अव्ययम् अनुत्तमम् न अहं प्रकाशः सर्वस्य योगमाया समावृतः मूढः अयं न अभिजानाति लोकः माम् अजम् अव्ययम् वेद अहं समतीतानि वर्तमानानि च अर्जुन भविष्याणि च भूतानि माम तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तु अन्तर्गतं पापं जनानां पुण्यकर्मणां ते द्वन्द्व मोहनिर्मुक्ताः भजन्ते मां दृढव्रताः जरामरणमोक्षाय माम् आश्रित्य यतन्ति ये जरामरणमोक्षाय माम आश्रित्य जरामरणमोक्षाय माम आश्रित्य यतन्ति ये ते ब्रह्म तत् विदुः कृष्णम् अध्यात्मं कर्म च अखिलम्।
स अधिभूत अधिदेवम् माम स अधियज्ञम् च ये विदुः प्रयाणकाले अपि च माम् ते विदुः युक्त चेतसः। इस प्रकार से भगवद गीता का अध्याय 7 पूर्ण हुआ। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ सप्तमो अध्यायः। श्री भगवान उवाच मय्यासक्त मनाः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं माम यथा ज्ञास्यसि तच्छृणु ज्ञानन्तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यत्ततिसिद्धये यत् तामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खग् मनोबुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदन्धार्यते जगत्। एतद्योनिनिभूतानि सर्वाणीत्युपधारय अहं कृत्सन्नस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरन्नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दखे पौरुषन्नषु पुण्यो गन्धः पृथिव्याञ्च तेजश्चास्मि विभावसौः। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं। बलं बलवताञ्चाहं कामरागविवर्जितं। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवैति तान् विद्धि न त्वहन्तेषु ते मयि। त्रिभिर्गुणमय्यैर्भावैरेभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। देवीहेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः। माययापहृता ज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनास सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशिष्यते। प्रियो हि ज्ञानीनो तेऽर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मेव मे मतम्। आसितस्स सहि युक्तात्मा मामे वानुत्तमाङ्गतिं। बहुनां जन्म नामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति
सह महात्मा सुदुर्लभः। कामैस्तैश्रुतैर्हृत ज्ञाना प्रपद्यन्तिन्य देवताः, तन्तन्नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यान्तनुं भक्तश्रद्धयार्चितुमिच्छति, तस्य तस्याचलां श्रद्धान् तामेव विदधाम्यहम्। सतया श्रद्धया युक्तस्तस्याराध नमीहते, लभते च ततः कामान् मय्येव विहितान् हितान्। अन्तिवत्तु फलं तेषां तद्भवद्यल्पमेधसां, देवान् देव यजूयान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धयः, परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः, मूढो यन्नाभिजानाति लोको मामज्मव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन, भविष्याणि च भूतानि मान्तु वेद न कश्चन। इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत, सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। एशान्त्वन्गतं पापेन जनानां पुण्यकर्मणां, ते द्वन्द्वमोह निर्मुक्ता भजन्ते मां तृणव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ते, ते ब्रह्म तद्विदः कृत्स्नस्य अध्यात्मं कर्म चाखिलं। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः, प्रयाणकालेऽपि च मान ते विदुर्युक्तचेतसः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः, हरये नमः। कृष्ण हरे कृष्ण, कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण, कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। अथ सप्तमो अध्याय, ज्ञान विज्ञान योग, भगवत ज्ञान। श्री भगवान उवाच, मय्या सक्त मना पार्थ, योगं युञ्जन्मदाश्रय, असंशयं समग्रं मां यथा ग्राह्यसि तुक्ष्णु तक्ष्णु। ज्ञानं तेहं सविज्ञानमिदं वक्ष्याम शेषतः, यज्ञात्वा नेह भूयोन्य ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्त्रेषु कश्चिदति सिद्धये, यत् तामपि सिद्धानां कश्चिन्मां वेति तत्त्वतः। भूमिरापो नलो वायुः, खं मनो बुद्धिरेव च, अहंकार इति यं मे भिन्ना प्रकृतिरष्टदा। अपरे मे मितस्त्वन्यन्यां प्रकृतिं विद्धिं मे परां, जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनिभूतानि सर्वाणीत्युपधारय, अहं कृष्णस्य जगतः प्रभव प्रलयस्तदा। मत्तपरतरं नान्य
कृश्च दत्से धनंजय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रसो अहम् अप्सु कौन्तेय प्रभास रसो अहम् अप्सु कौन्तेय प्रभास्मि शशिशूर्ययो प्रणव सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिं महत्तास्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतशब ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वं तेषु ते मयि त्रिभिर्गुणमयैर्भावैर्भावैरभि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परव्ययम् परं व्ययम् देवी एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतं तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायया प्रतिज्ञाना आसुरं भावमाश्रिता चतुर्विद्या भजन्ते मां जना सुकृतिर्नोऽर्जुन आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतशब तेषां ज्ञानी नित्ययुक्तम् एक भक्तिर्विशेष्यते प्रियो हि ज्ञानिनो अर्थ्यम् अहं स च मम प्रिय उदाराः सर्व एवेते ज्ञानी त्वात्ममैव मे मतम् आस्थित स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभ कामेस्तेस्ते हतज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियमास्थाय प्रकृत्या निहता स्वया यो यो म्यां म्यां तनुभक्त श्रद्धयार्चितुमिक्षति तस्य तस्य चलां श्रद्धां तामेव विदधाम्यहम् स तया श्रद्धया युक्त तस्य आराधनमीहते लभते च तत कामान् मन्येव विहतानितान् अन्तवन्तु फलं तेषां तद्भव अल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामपि अवक्त्यं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः परं भावं जानन्तो मया ममाव्ययं मनुत्तमं नाहं प्रकाश सर्वस्व योगमाया समावृत मूढो अयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मातु वेदन कश्चन इक्षाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां त्वे द्वन्द्वमोहनिर्मुक्ता भजन्ति माम दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदु कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तचेतसः
ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भगवत ज्ञान नामो सप्तमो अध्यायः। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण। नमस्कार, मैं डॉक्टर दामोदर राम कुलकर्णी भगवद्गीता पठन कर रहा हूँ। अध्याय सातवा, पहले भगवान का ध्यान करते हैं। वसुदेव सुतम देवम तुम सुषाणुरवर्धनम देवकी परमानंदम पुष्टम वंदे जगद्गुरुम ओम श्री परमात्मने नमः। श्रीमद् भगवत गीता अथ सप्तमो अध्यायः। श्री भगवानुवाच मय्या सक्तमनाफाह योगं युञ्जन् मदाश्रयः असंशयं समग्रं मां यथा ज्ञासि तत्सुणु ज्ञानं तेहं सविज्ञानं इदं वक्षाप्यशेषतः यज्ञात्वा नेयभूयो न ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मान् वेत्ति तत्त्वतः भूमिरापो नलो वायु खम्मनो बुद्धिरेव च अहंकार धियं मे भिन्ना प्रकृतिरष्टदा एतद्योनीनि भूतानि सर्वाणि त्युपधारय अहं कृष्णश जगत प्रभव प्रलयस्तदा मत्तः परतरं नात्यं किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणायव रसोऽहमप्सि कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दखे पौरशाम्नुषु पुण्यो बन्धो पृथिव्याञ्च तेजःशास्मि भावसु जीवनं सर्वभूतेषु तपःशास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धिपाद सनातनम् बुद्धिर्बुद्धिर्मतामस्मि तेजस्तेजस्विनामहम् बलं बलवताञ्चाहं कामरागविवरजितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विकाभाव राजसा तापसाश्रये मत्त एवैति तन्विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयैर्भावे एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् देवी हेषां गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्टितुनो मूढा प्रपद्यन्ते नराधमाः मायया पुरज्ञानाम् आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतोऽर्जुन आर्थो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनाथर्थम् अहं स च मम प्रियः उदारा सर्व एवैते ज्ञानी त्वात्मैव मे पदम् आसितः स हि युक्ता त्वा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समात्मा सुदुर्लभः कामैस्तैस्तैर्तज्ञानां प्रपद्यन्ते न देवताः तं नियममाहाय प्रकृत्या नियता त्वया यो यो याम्यां तनुं भक्त्यां श्रद्धयार्चितमिच्छतु तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया सतया युक्तः तस्याराधनमीहते लभते च तत्कामान् मामेव विहितानि तान् अन्तवन्तु फलं तेषां तद्भवत्तल्पभेदसां देवान् देव यजो यान्ति मदभक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते कामबुद्धयः
परम भाव जानन्तो मामा व्यमनुत्तमम् नाहं प्रकाशं सर्वस्य योगमाया समाहृतः मूढोऽयं नाभिजानाति नोको मामजमं विजम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्व मोहेन भारत सर्वभूतानि सम्मोहं सर्गे शान्ति परन्तपो एषां पन्दगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्व मोह निर्मुक्ता भजन्ते मां दृढव्रताः जरामरण मोक्षाय मामाश्रित्ययतन्ति ये ते ब्रह्म तद्विदकृष्टम् अध्यात्मं कर्म चाखिलं सर्वभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुरयुक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः हरये नमः हरये नमः हरये नमः ॐ तत्सत् श्रीकृष्णार्पणमस्तु।